2026 साल सूर्य देव का वर्ष है। रोज सिर्फ 10 मिनट इस पवित्र सूर्य मंत्र को सुनिए। आज ही आपके जीवन से धन की कमी दूर होगी, आपको स्वस्थ और निरोग जीवन प्राप्त होगा। सूर्य देव ऊर्जा, आत्मविश्वास और सफलता का देवता है। इस मंत्र के नियमित श्रवण से धन की कमी धीरे धीरे दूर होती है, दारिद्रता का नाश होता है और जीवन में स्थिति और समृद्धि आती है। सूर्य देव की कृपा से जीवन में सुख, शांति और धन प्राप्ति होता है और निरोग जीवन की प्राप्ति भी होता है। आज से ही संकल्प ले, रोज सूर्य मंत्र का श्रवण करें और अपने जीवन में चमत्कार देखिए। तो फिर आइए दोस्तों, सुनते हैं सूर्य देव का उस पवित्र मंत्रों को। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। नमो जबाकुसुम शंकाशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्।
नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् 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 नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं
धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जवाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्
नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं धन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशं कश्यपियं महाद्युतिं
धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशङ्कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशङ्कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् नमो जबाकुसुमशङ्काशङ्कश्यपियं महाद्युतिं धन्तारिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्